अध चतुर्थोऽध्यायः। सूत उवाच प्रदीपेददिवं यादे शन्दनु सत्यविक्रमः बभूव मृगयाशीलो निघ्नन् व्याघ्रान् मृगान् नृपः स कदाचिद्वेन घोरे गङ्गातीरे चरन् नृपः ददर्श मृगशाभाक्षीं सुन्दरीं चारुभूषणां दृष्ट्वा तां नृपतिर्मग्नः पित्रोक्तेयं वरानना रूपयौवनसम्पन्ना साक्षाल्लक्ष्मीरिवापरा पिबन्मुखाम्बुजं तस्य न तृप्तिम् आगमन् नृपः हृष्टरोमाभवत्तत्र व्याप्तचित्त इवानघ महाभिषं सापि मत्वा प्रेमयुक्ता बभूवः किञ्चिमन्दस्मिदं कृत्वा तस्तावग्रे नृपस्य स वीक्षतामस्सिदापाङ्गी राजा प्रीतमना भृशम् उवाच मधुरं वाक्यं सन्द्वायन् श्लक्ष्णया गिरा देवी वा त्वं च वो मानुषी वा मरानने गन्धर्वी वा दयक्षी वा नागकन्याप्सरापि वा यासि काशी वरारोहे भार्या मे भव सुन्दरी प्रेमयुक्तस्मितैव त्वं धर्मपत्नी भवाभ्य मे सूत उवाच राजा तां नाभिजानाति गङ्गेयमिति निश्चितं महाभिषं समुत्पन्नं नृपं जानाति जाह्नवी पूर्वप्रेमः समायोगा श्रुत्वा वाचं नृपस्य ताम् उवाच नारी राजानं स्मितः पूर्वम् इदं वचः स्तुव्याज जानामि त्वां नृपश्रेष्ठ प्रदीपतनयनं शुभं कानवाञ्चति चार्वाङ्गी भावित्वात् सदृशं पतिम् वाग्बन्धेन नृपश्रेष्ठ करिष्यामि पदिं किल शृणु मे समयं राजन् वृणोमि त्वां नृपोत्तम यच्च कुर्यामहं कार्यं शुभं वा यदि वा शुभं न निषेध्या त्वया राजन् अव्यक्तं तदा प्रियं यदा च त्वं नृपश्रेष्ठ न करिष्यसि मे वचः तदा मुक्त्वा गमिष्यामि स्वेष्टदेशं च मारिष स्मृता जन्म वसूनां सा प्रार्थनापूर्वकं हृदि महाभिषस्य प्रेमाथ विचिन्त्यैव च वाजाह्नवी तदेत्युक्ता सा देवी चकार नृपिं पतिम् एवं वृथा नृपेणाथ गङ्गामानुषरूपिणी नृपस्य मन्दिरं प्राप्ता सुभगा वरवर्णिनी नृपतिस्तां समद्दात्साद्य चिक्रीडोपनवने शुभे सापि तं रमयामास भावज्ञा वैवराङ्गना न बुबोध नृपक्रीडन् गदान् वर्षगणानध सत्तया मृगशाभाक्ष्या शक्ष्या शतक्रतुर्यथा सा सर्वगुणः सम्पन्ना सोऽपि कामविचक्षणः रेमादे मन्दिरे दिव्ये रमा नारायणाविव एवं गच्छति काले सा ददारत् नृपतेस्तदा गर्भं गङ्गावसुं पुत्रं सुशुभे चारुलोचना जातमात्रं सुतं वारि शिक्षेपैवं द्वितीयके तृतीये चतुर्थेद पञ्चमे षष्ठ एव च सप्तमे वाहते पुत्रे राजा चिन्तापरोऽभवत् किं कर्याममृद्यवंशो मे कथं स्यात् सुस्थितो भुवे सप्तपुत्रा कदा नूनम् अनया पापरूपया निवारयामि यदि मां त्यक्त्वा यास्यति सर्वदा अष्टमोऽयं सुसम्प्राप्तो गर्भो मे मनसि स्थितः निवारयामि च चेदद्य सर्वधेयं जले क्षिपेत् भविता वा न वाचाग्रे संशयोऽयं ममाद्भुतः सम्भवेचि च दुष्टेयं रक्षयेद्वा न रक्षयेत् एवं संशयिते कार्ये किं कर्तव्यं मयाधुना वंशस्य रक्षणार्थं हि यज्ञकार्यः परो मया तदकाले यदा जातः पुत्रोऽयम् अष्टमो वसुः मुनिर्येण कृता धेनुर्नन्दिनी स्त्रीजितेन हि तं दृष्ट्वा नृपतिपुत्रं तामुवाच पदन्पदे दासोऽस्मि तव तन्वङ्गी प्रार्थयामि शुचिस्मिते पुत्रमेकं पुषामेन्यं देहि जीवितमध्य मे हिंसिता सप्तपुत्रा मे करभोरुत्वया शुभाः अष्टमं रक्ष शुश्रोणि पदामि तव पादयोः अन्यद्वै प्रार्थिनं तेद्य ददाम्यदच्च दुर्लभं वंशो मे रक्षणीयोऽद्य
त्वया परमशोभने अपुत्रस्य गतिर्नास्ति स्वर्गे वेदविदो विदुः तस्मादद्य वरारोहे प्रार्थयाम्यष्टमं सुतम् इत्युक्ता विगृहीत्वा तं यदा गन्तुं समुत्सुका तदा सकुपितो राजा तामुवाजादिदुःखितः पापिष्टे किं करोम्यद्य निरयानभिवेशि किं कासि पापकराणानां त्वं पुत्री पापरता सदा यदेचं गच्छ वा तिष्ठ पुत्रो मे स्थीयतामिह किं करोमि त्वया पापे वंशन्दकरयानया एवं वदन्ति भूपाले सा गृहीत्वा सुतं शिशुं गच्छन्ती वचनं कोप संयुधा तमुवाचः पुत्रकामासुतं त्वेनं पालयामि वने गता समयो मे गमिष्यामि वचनं ह्यन्यथा कृतं गङ्गा मा वै विजाहिनीः देवकार्यार्थमागतां वसवस्तु पुरा सप्ता वसिष्ठेन महात्मना व्रजन्तु मानुषीं योनिं स्थितां चिन्तारुस्तातु मे दृष्ट्वेदां प्रार्थयामासुर्जननीनो भवानखे तेभ्यो दत्त्वा वरं जाता पत्नीदे नृपसत्तम देवकार्यार्थसिद्ध्यर्थं जानीहि सम्भवो मम सप्तते वसवपुत्रा मुक्ता शाबाद्यशे स्तुते कियन्दं कालमेकोऽयं तव पुत्रो भविष्यति गङ्गा दत्तमिमं पुत्रं गृहाणः शन्दनो स्वयं वसुं देवं विदित्वैनं सुखं भंशुव सुतोद्भवं गङ्गेयोऽयं महाभाग भविष्यति बलादिकः आद्यरात्र नयाम्येयं नत्र त्वं वै मया वृतः दास्यामि यौवनं प्राप्तं पालयित्वा महीपते न मातृरहितः पुत्रो जीवेन च सुखी भवेत् इत्युक्त्वान्तर्ददे गङ्गा तं गृहीत्वा च बालकं राजा चातीव दुःखार्थः संस्थितो निजमन्दिरे भार्या विरहजं दुःखं तदा पुत्रस्य चाद्भुतं सर्वदा चिन्तयन्नास्ते राज्यं कुर्वन् महीपतिः एवं गच्छन्ति कालेथ नृपतेर्मृगयां गतः निघ्नन् मृगगणान् बाणैर्महिषान् सूकरानपि गङ्गातीरमनुप्राप्तः स राजा शन्दनुजस्ततः नदीं स्तोकजलां दृष्ट्वा विस्मितः स महीपतिः तत्र पश्यात् कुमारं तं मुञ्जन्तं विशिकान् बहून् आकृष्य च महाचापं क्रीडन्तं सरितस्तटे तं वीक्ष्य विस्मितो राजा न स्म जानाति किञ्चन नोपलेभे स्मृतिं भूपः पुत्रोऽयं मम वा न मा दृष्ट्वाप्यमानुषं कर्म बाणेषु लघुहस्तदां विद्यां वा प्रतिमां रूपं तस्य वै स्मरसन्निभं पप्रच्छ विस्मितो राजा कस्य पुत्रोऽसि चानक नोवाच किञ्चिद्वीरोऽसौ मुञ्जन् शीलीमुखानदा अन्तर्यानं गतः सोद राजा चिन्तातुरोऽभवत् कोऽयं मम सुतो बालक किं करोमि व्रजामिकम् गङ्गातुष्टावभूपालः स्थितस्तत्र समाहितः दर्शनं सा ददौ चाद चारुरूपा यदा पुरा दृष्ट्वा तां चारु सर्वाङ्गीं बभषे नृपति स्वयं कोऽयं गङ्गे गदो बालो मम द्वं दर्शयाधुना गङ्गोवाच पुत्रोऽयं तव राजेन्द्र रक्षितश्चष्टमो वसुः ददामि तव हस्ते तु गङ्गाङ्गेयोऽयं महातपाः कीर्तिकीर्ता कुलस्यास्य भविता तव सुव्रता पठितस्त्वखिलान् वेदान् धनुर्वेदं च शाश्वतं वसिष्ठस्याश्रमे दिव्ये संस्थितोऽयं सुतस्तव सर्वविद्याविदानज्ञः सर्वार्थकुशलशुचिः यद्वेदज्जाक्मज्ञोऽसौ तद्वेदायं सुतस्तव गृहाण गच्छ राजेन्द्र सुखी भव नराधिप इत्युक्त्वान्तर्ददे गङ्गा दत्त्वा पुत्रं नृपया वै नृपतिस्तु मुदा युक्तो बभूवादिसुखान्वित समालिङ्ग्य सुतं राजा समाख्यायाच्चमस्कतं तमारोप्य ददे पुत्रं स्वपुरं सत्प्रवचक्रमे गत्वा जहाह्वयं राजा चकारोत्सवमुत्तमं द्वैवज्ञं च समाहूय पप्रच्छच्च शुभं दिनं समाहूय प्रजा सर्वाः सचिवान् सर्वशुभान् यौवराजेत गाङ्गेयं स्थापयामास पार्थिवः
कृत्वा तं युवराजानां पुत्रं सर्वगुणान्वितं सुगमासतधर्मात्मा नः सस्मारच्च जाह्नवीं सूत उवाच एतद्वक्कथितं सर्वं कारणं वस्सु शाचपचं गङ्गेयस्य तदोत्पत्तिं जाह्नव्या सम्भवं तदा गङ्गावत्तरणं पुण्यं वसूनां सम्भवं तदा यः शृण्वोति नरपापाम्युच्यते नात्र संशयः पुण्यं पवित्रमाख्यानं कथितं मुनिसत्तमाः यदा मया श्रुतं व्यास्यात् पुराणं वेदसंविदं श्रीमद्भागवतं पुण्यं नानाख्यानकदान्विदं द्वैपायनमुखोद्भूतं पञ्चलक्षणसंयुधं शृण्वतां सर्वपापज्ञं शुभदं सुखदं तदा इतिहासम् इमं पुण्यं कीर्तिदं मुनिसत्तमः इति श्रीदेवी भागवते द्वितीयस्कन्धे चतुर्थोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द